इयम् आकाशवाणी। वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। यः दिवसे नवदिल्ल्यां भारत जर्मनी देशयो मध्ये बहुपक्षीय संस्थानेषु परिष्काराय आतंकवादमपाकरणाय च इत्यादिषु विविध विषयेषु परिचर्चा संजाता। प्रधानमन्त्री नरेन्द्र मोदी यः दिवसे नवदिल्ल्यां वरिसु कन्नड डिमडिमुआ इति सांस्कृतिक महोत्सवस्य उद्घाटनं विहितवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य 11 वादने आकाशवाणीतः मन की बात इति कार्यक्रम माध्यमेन देश विदेशस्य श्रोतृभिः साकं स्वविचारान् प्रकटयिष्यति। मेघालय नागालैंड विधानसभा निर्वाचनानां निर्वाचन प्रचारं ह्यः समाप्तः जातः। श्वः 59 आसनानां कृते द्वयोः राज्ययोः मध्ये मतदानं भविष्यति। अपि च क्रीडावार्तासु, महिला 20-प्रति20 विश्व चषक क्रिकेट प्रतिस्पर्धायां अद्य निर्णायक चक्रे दक्षिणाफ्रीका ऑस्ट्रेलिया दलयोर्मध्ये स्पर्धा भविष्यति। इदानीं वार्ताः विस्तरेण। यः दिवसे नवदिल्ल्यां भारत जर्मनी देशयो मध्ये बहुपक्षीय संस्थानेषु परिष्काराय आतंकवादमपाकरणाय च इत्यादिषु विविध विषयेषु परिचर्चा संजाता। परिचर्चायाः अनन्तरं वार्ताहरान् सम्बोधयन् श्रीमोदिना प्रोक्तं यत् आतंकवादं विरुध्य भारत जर्मनी देशयोर्मध्ये सक्रिय सहभागिता वर्तते। उभयो मिलित्वा अस्य कृते विविधाः उपायाः करिष्यन्ति। अवसरेऽस्मिन् जर्मन चांसलर ओलाफ शोल्ज प्रोक्तवान् यत् भारते बहुविधाः प्रतिभाः सन्ति। अस्मिन् समये 800+ जर्मन समूहाया भारते सक्रिया सन्ति, तेषु एव 1000+ संलग्ना सन्ति। प्रधानमन्त्री नरेन्द्र मोदी ह्य दिवसे नवदिल्ल्यां वरिसु कन्नड डिमडिमुआ इति सांस्कृतिक महोत्सवस्य उद्घाटनं विहितवान्। अवसरेऽस्मिन् असौ प्रोक्तवान् यत् परम्परा प्रौद्योगिकी च नवीन भारतस्य भाव अस्ति। सममेव उक्तवान् यत् भारतं विकासं विरासतं च समेत्य अग्रेसरति। अपि च सबलं प्रतिपादितवान् यत् भारतं प्राचीनमन्दिराणां सांस्कृतिककेन्द्राणां च पुनरोद्धारं करोति। अपरतः डिजिटल आयव्यये सर्वोत्कृष्टरूपेण अग्रे संवर्धयति। प्रधानमन्त्री नरेन्द्र मोदी अद्य 11 वादने आकाशवाणीतः मन की बात इति कार्यक्रममाध्यमेन देश विदेशस्य श्रोतृभिः साकं स्वविचारान् प्रकटयिष्यति। मासिक कार्यक्रमस्यास्य एषः 98 भागः विद्यते। प्रसारणस्यास्य प्रत्येकमासस्य अन्तिमे रविवासरे भवति। मेघालय नागालैंड विधानसभा निर्वाचनानां निर्वाचन प्रचारं ह्यः समाप्तः जातः। श्वः 59 आसनानां कृते द्वयोः राज्ययोः मध्ये मतदानं भविष्यति। नागालैंडे भारतीय जनता पार्टी इति दलेन एकम् आसनं निर्विरोधेन विजितम्। यूडीपी प्रत्याशीयः मृत्योः कारणात् सो ह्योंग विधानसभायाः निर्वाचनं स्थगितमस्ति। मतदानस्यास्य गणना मार्चमासस्य द्वितीये दिनांके भविष्यति। सहैव त्रिपुरा निर्वाचनस्य मतदानगणना अपि द्वितीये दिनांके भविष्यति। महिला 20-प्रति20 विश्व चषक क्रिकेट प्रतिस्पर्धायां अद्य निर्णायक चक्रे दक्षिणाफ्रीका ऑस्ट्रेलिया दलयोर्मध्ये स्पर्धा भविष्यति। इयं स्पर्धा केपटाउन नगरस्य न्यूलैंड क्रिकेट क्रीडांगणे भविष्यति। भारतीय समयानुसारं स्पर्धा सायं 6 समारप्स्यते। 74वें अन्ताराष्ट्रिय मुष्टामुष्टि प्रतिस्पर्धाया अन्तिमे चक्रे भारतीया क्रीडका गोविन्द कुमार साहनी अनामिका अनुपमा च प्रविष्टवन्त। इयं प्रतिस्पर्धा बुल्गारियाया सोफिया नगरे प्रचाल्यमाना वर्तते। गोविन्द पुरुषवर्गस्य 48वें उपान्त्यचक्रस्य क्रीडायां जॉर्जिया देशस्य लुका कुब्लाशविली विरुद्धम् आसीत् इति वार्ताः।